नमः श्रीयतिराजाय विवेकानन्दसूरये सच्चित्सुखस्वरूपाय स्वामिने तापहारिणे स्वामिने तापहारिणे। आदिशिव समारंभां शंकराचार्य मध्यमाम् अस्मदाचार्य पर्यन्तां वंदे गुरु परंपराम्। परमादरणीयानां सर्वतंत्र स्वतंत्राणां गौरी केदारेश्वर स्वरूपाणां अस्मद् विद्या गुरूणां चरणारविन्दयोः साष्टांगं प्रणिपत्य पूज्यानां पूतान्तःकरणानां स्वामी चरणानां चरणारविन्दयोः सश्रद्धं प्रणिपत्य उपस्थितान् विदुषश्च प्रणम्य अद्यतनं व्याख्यानम् आरभ्यते। पूर्वस्मिन् व्याख्याने ईषत् नव्याभिमतम् अर्थवत्वम् अस्माभिः चर्चितमासीत्। तत्र एतत् संज्ञा फलभूत विभक्तीतर समभिव्यहारानपेक्षया लोके अर्थ विषयक बोधजनकत्वम् अर्थवत्वम् इति अर्थवत्वस्य लक्षणं नव्यैः स्वीकृतं वर्तते। विभक्तौ एतत् संज्ञा फलभूतत्वं किमर्थम् उपलक्षणतया प्रदत्तं वर्तते। तस्यापि व्यावृत्त्यं प्रदर्शितं राज्ञः पुरुषः इत्येतत् समुदाय घटक राज्ञा पुरुष विसर्गान्त विसर्गरहित राज्ञः पुरुष इत्यस्य प्रातिपदिक संज्ञा मा भूत्। तदर्थं विभक्तौ एतत् संज्ञा फलभूतत्वं विशेषणं दत्तमस्ति। पुनश्च नयार्थक द्वयस्योपादानं किमर्थम्। एतत् संज्ञा फलभूत विभक्ति समभिव्यहारापेक्षया लोके अर्थ विषयक बोधजनकत्वम् एव अर्थवत्वमस्तु। नयार्थक द्वयस्योपादानं किमर्थम् तदा दधि मधु इत्यत्र अर्थवत्व सिद्ध्यर्थं नयार्थक द्वयस्योपादानं कृतं वर्तते इति पूर्वेद्युः अस्माभिः विचारितम् आसीत्। अत्र
अद्य अत्र विचार्यते लक्षणे यत् समभिव्यहार पदम किमर्थम् केवलम् एतत् संज्ञा फलभूत विभक्तितरानपेक्षया लोके अर्थ विषयक बोधजनकत्वम् अर्थवत्वम् तथा च रामादि शब्देषु अर्थवत्वं सिद्ध्यति। दधि मधु इत्यादौ अपि अर्थवत्वाभावः न संघटते इति कृत्वा न क्वचित् दोषः। तथा ही एतत् संज्ञा फलभूत विभक्तितरान अपेक्षया लोके अर्थ विषयक बोधजनकत्वम् इत्युच्यमाने राम इत्यस्य प्रातिपदिकत्वं सिद्ध्यति अर्थवत्वात्। यतोहि एतस्य राम इत्यस्य या प्रातिपदिक संज्ञा तत्फलभूता विभक्तिः उत्पत्स्यमान स्वादि विभक्तिः तदितर घटपटादिः तत्समभिव्यहारानपेक्षया लोके अर्थ विषयक बोधजनकत्वं राम शब्दे वर्तते। अतः अत्र अर्थवत्वं निरुक्तार्थवत्वम् अस्ति। राज्ञः पुरुषः इत्येतत् वाक्य घटक राज्ञः पुरुष इति विसर्गरहितस्यापि इदानीं न प्रातिपदिकत्वापत्तिः अर्थवत्वाभावात्। यतोहि एतस्य राज्ञः पुरुष इति विसर्गरहितस्य समुदायस्य प्रातिपदिक संज्ञा चिकीर्षिता वर्तते। तथा च एतत् पदेन विसर्गरहितः राज्ञ पुरुष इति समुदायः गृह्यते। तत्फलभूता विभक्तिः उत्पत्स्यमान सुविभक्तिः तदितर पुरुष शब्दात् आगता सुविभक्तिः तत्समभिव्यहारापेक्षया एव लोके अर्थ विषयक बोधजनकत्वम् अस्ति। अनपेक्षया तत्समभिव्यहारानपेक्षया लोके अर्थ विषयक बोधजनकत्वं न वर्तते इति कृत्वा अर्थवत्वाभावादेव न प्रातिपदिकत्वम्। दधि मधु इत्यत्रापि न दोषः। यतोहि एतत् संज्ञा फलभूत विभक्तिः सुविभक्तिः तदितर घटपटादि तदनपेक्षया एव लोके अर्थ विषयक बोधजनकत्वम् अस्ति। तर्हि सर्वत्रापि लक्षणं समन्वेति समभिव्यहार पदाभावेपि तर्हि लक्षणे समभिव्यहार पदम किमर्थम् इति चेत् उच्यते यदा अर्थवत्व लक्षणे समभिव्यहार पदं न दीयते तदा असंभवः स्यात्। यतोहि कस्यापि शब्दस्य प्रातिपदिक संज्ञा न स्यात्। कथम्? एकः नियमः वर्तते अस्तिर्भवन्ति परः अप्रयुज्यमानोऽप्यस्ति इति भाष्यवचनम्। तथा च एतन्मूलक एव नियमः लोके वर्तते सर्वं वाक्यं क्रियायां परिसमाप्यते। एवंच राम इत्यादौ अपि अन्ततो गत्वा भवन्ति परः अर्थात वर्तमानकालिकः क्रियाबोधकः अस्ति इति शब्दः वर्तते। तर्हि रामो अस्ति सर्वदा इत्यस्मात् शब्दादेव अर्थबोधः स्यात्। तथा च अधुना अर्थवत्व लक्षणे समभिव्यहार पदं नास्ति चेत् राम शब्दे अर्थवत्व न स्यात्। यतोहि
राम इत्यस्य प्रातिपदिक संज्ञा चिकीर्षिता, अतः एतत् पदेन राम इत्यस्य ग्रहणं। तत्फलभूता विभक्तिः उत्पत्स्यमान सुविभक्तिः तदितर अस्ति इति क्रियापदं तदपेक्षया एव लोके अर्थ विषयक बोधजनकत्वं जनन योग्यत्वं वा राम शब्दे वर्तते। अतः राम शब्दे अर्थवत्वं न स्यात्, तथा च क्वचिदपि प्रातिपदिक संज्ञा न स्यात्। यतो हि सर्वत्रापि सर्वं वाक्यं क्रियायां परिसमाप्यते इति नियमेन क्रियावाचक पद समभिव्यहारम् अपेक्ष्यैव लोके अर्थ विषयक बोधजनकत्वं कस्यापि शब्दस्य वर्तते। लोके अर्थ विषयक बोधजनकत्वम् इत्युक्ते निराकांक्षार्थ बोधजनकत्वम्। अस्ति इति पदं विना निराकांक्षार्थ बोधजनकत्वं न वर्तते। सर्वं वाक्यं क्रियायां परिसमाप्यते अथवा अस्तिर्भवन्ति परः अप्रयुज्यमानोऽप्यस्ति इति किमर्थम् उच्यते? यतो हि यावत् क्रियावाचक शब्दस्य प्रयोगः न क्रियते तावत् लोके निराकांक्ष अर्थबोधः न संभवति। रामः इत्युच्यमाने किम्? गतः, गमिष्यति, अस्ति वा। यदा रामः गतः इति उच्यते तदा तु, अथवा रामः अगच्छत् इति उच्यते तदा तु निराकांक्षार्थबोधः भवति। अगच्छत्, अस्ति, गमिष्यति इत्यादि क्रियावाचक पद प्रयोगं विना निराकांक्षार्थबोधः न भवति। अतः सर्वं वाक्यं क्रियायां परिसमाप्यते इत्यस्य अयमेव अर्थः यत् क्रियावाचक पदस्य प्रयोगे सत्येव वाक्यात् निराकांक्षार्थबोधो भवति। तर्हि अन्ततो गत्वा यत्र काचित् क्रिया न भवति तत्र अस्ति इति क्रियावाचकं पदम् अध्याह्रियते। तथा च इदानीम् अस्ति इति इत्यपेक्षया एव लोके अर्थ विषयक बोधजनकत्वं राम शब्दस्य वर्तते। अतः तस्य प्रातिपदिक संज्ञा न स्यात् अर्थवत्वाभावात्। एतत् असंभव दोष वारणाय समभिव्यहार इति पदं लक्षणे उपात्तम्। यदा समभिव्यहार इति पदं दीयते तदानीं न दोषः। कथं? समभिव्यहारो नाम नियत पूर्वा परिभाव संबंधः। नियमेन तस्य पदस्य प्रयोगः पूर्वं स्यात् अथवा सशब्दः नियमेन परः प्रयुज्यमानः स्यात्, तदा एव समभिव्यहार इति वक्तुं शक्यते। किन्तु अस्ति रामः, रामोऽस्ति इति उभयथापि प्रयोगसत्वात् उभयोः प्रयोगयोः साधुत्वात् अस्ति इति समभिव्यहार पदबोध्यः न भवति। नैयत्येन पूर्वा परिभाव रूप संबंधस्य अस्ति पदे अभावात्। अतः एतत् संज्ञा फलभूत विभक्तितर यद्यपि अस्ति इति पदं वर्तते किन्तु तत्समभिव्यहारः, तस्य समभिव्यहारः नास्ति। समभिव्यहार इत्युक्ते तस्य नियत पूर्वा परिभाव संबंधः न वर्तते। नियमेन यदि अस्ति पदस्य पूर्व प्रयोगः एव स्यात् तथा सति रामोऽस्ति इति प्रयोगस्य असाधुतापत्तिः। नियमेन यदि पर एव प्रयोगः स्यात् तर्हि अस्ति रामः इति प्रयोगस्य असाधुतापत्तिः। अतः
समभिव्याहृत शब्देन नियत पूर्वा परिभाव संबंध विरहवतः शब्दस्य ग्रहणं कर्तुं न शक्यते। तस्मात् अत्र न दोषः। एवंच असंभव दोष वारणार्थं समभिव्यहार इति पदं प्रदत्तं वर्तते। इदानीं लोके इति पदं किमर्थं? तर्हि उच्यते लोके इति पदं मास्तु, केवलम् एतत् संज्ञा फलभूत विभक्तीतर समभिव्यहारानपेक्षया अर्थ विषयक बोधजनकत्वम् अर्थवत्वम्। लोके इति पदं किमर्थं दीयते? लोके इति पदं न दीयते चेत् अर्थबोधस्तु शास्त्रे लोके उभयत्रैव भवति। लोकशास्त्रातिरिक्तम् अर्थबोधाधिकरणं किमपि नास्ति। तर्हि लोके इति पदं किमर्थं दीयते? तर्हि उच्यते लोके इति पदं न दीयेत। तथा सति हरिषु इत्यत्र प्रत्ययस्यापि अर्थवत्वं स्यात्। यतोहि हरिषु इत्यत्र षु इत्यस्य प्रातिपदिक संज्ञा चिकीर्षिता वर्तते। अतः एतस्य हरिषु घटक षु इत्यस्य प्रातिपदिक संज्ञा तत्फलभूता विभक्तिः उत्पत्स्यमान स्वादि विभक्तिः तदितर यद्यपि प्रकृतिः भवति तथापि तत्समभिव्यहारानपेक्षया एव शास्त्रे अर्थ विषयक बोधजनकत्वं वर्तते सप्तम्यधिकरणे इत्यादि सूत्रारंभ सामर्थ्यात्। अधिकरणे अर्थे एव सप्तमी भवति, तर्हि सप्तम्याः अधिकरणत्वम् अर्थः। अतएव आश्रयोरब्धिरुद्देश्यः सम्बन्धः शक्तिरेव वा यथा यथं विभक्त्यर्थाः सुपां कर्मेति भाष्यतः। तर्हि आश्रयः अब्धि उद्देश्यं सम्बन्धः शक्ति एते विभक्त्यर्थाः वर्तन्ते। तर्हि विभक्त्या इमे अर्थाः शास्त्रे प्रतिपाद्यन्ते। तस्मात् शास्त्रे प्रकृति भागम् अनपेक्षयैव प्रत्ययस्य शास्त्रे प्रकृतिम् अनपेक्ष्यैव प्रत्ययस्य अर्थ विषयक बोधजनकत्वम् अस्ति। अतः सोह अपि अर्थवत्वेन प्रातिपदिकत्वं स्यात् तद्दोषवारणाय लोके। तथा च इदानीम् एतादृशार्थवत्व स्वीकारे प्रत्यय पर्युदासः न कर्तव्यः, प्रत्यय पर्युदासः विफलः इति शेखरकाराणां कथनमपि असंगतं स्यात्। अतः हरिषु इत्यत्र सु इत्यत्र अर्थवत्व वारणाय लोके इति पदं दीयते। एवंच यद्यपि शास्त्रे हरिपदम् अनपेक्ष्य सु इत्यस्य अर्थ विषयक बोधजनकत्वं वर्तते, हरिपदम् अनपेक्ष्य सुप्रत्ययः सप्तमी बहुवचन संज्ञकः सुप्रत्ययः अधिकरण रूपार्थ बोधं जनयति। तथापि लोके तु न तथा वर्तते। लोके तु न केवला प्रकृतिः प्रोक्तव्या, न केवलः प्रत्ययः इति भाष्यवचनात् केवलस्य प्रत्ययस्य प्रयोगाभावात् सप्रकृतेः प्रत्ययस्यैव प्रयोगारहत्वात् सु इति प्रत्ययः प्रकृतिम् अपेक्ष्यैव लोके अर्थ विषयक बोधं जनयति। अतः
लोके इति पदस्योपादाने सति हरिषु घटक सु इत्यत्र अर्थ विषयक बोधजनकत्वाभावात्, लोके अर्थ विषयक बोधजनकत्वाभावात् अर्थवत्वाभावेन न प्रातिपदिकत्वम्। तथा च इदानीं प्रत्यय एतादृशार्थवत्व स्वीकारे प्रत्यय परिउदासः विफलः इति मूलकाराणां नागेश भट्टानां वचनमपि स्वरसतः संगच्छते। एतावता लक्षण घटक पदानां सार्थक्यं दल सार्थक्यं वा संजातम्। इदानीं लक्षणं पर्यवसन्नम् एतत् संज्ञा फलभूत विभक्तितर समभिव्यहारानपेक्षया लोके अर्थ विषयक बोधजनकत्वम् अर्थवत्वम्। अत्र प्रश्नः यत् एतत् संज्ञा इत्यत्र समासः तत्र आचार्य, हाँ हरिषु इत्यत्र सु इत्यस्य प्रत्यय परिउदासेन वारणं न भविष्यति वा प्रातिपदिकसंज्ञया? अधुना सु इत्यस्य प्रत्यय परिउदासेन यदि वारणं क्रियते चेत् नागे ये एतादृशम् अर्थवत्वं स्वीकुर्वन्ति तेषां नये तु प्रत्यय परिउदासः एव नास्ति। एवं सत्यं। नागेश भट्ट मते प्रत्यय परिउदासः एव नास्ति। एवं आम् आचार्य। यदि अर्थवत्वम् अभ्युपेयते तर्हि हरिषु इत्यत्र शु इत्यस्य प्रातिपदिक संज्ञा वारणाय प्रत्यय परिउदासः आवश्यक एव स्यात्। तथा च प्रत्यय परिउदासः विफल एव इति कथनं ग्रन्थकर्तुः असङ्गतं स्यात्। अवगतम् आचार्य। एकः अन्यः प्रश्नः वर्तते। वदन्तु। प्रत्ययः स्वीयम् अर्थं कदा प्रतिपादयति? यदा प्रत्ययार्थस्य प्रकृत्यर्थेन सह अन्वयः भवति। एतद् अभिप्रायकः एव वचनः वर्तते, प्रकृत्यर्थान्वित स्वार्थबोधकत्वं प्रत्ययानाम् इति। तर्हि सुप्रत्ययार्थः अधिकरणरूपः अर्थः यदा प्रकृत्यर्थेन सह तस्य अन्वयः भवति तदा अधिकरणरूपः अर्थः प्रतीयते। इत्युक्ते अनेन किमागतं यत् हरिशब्द अपेक्षया एव अर्थविषयकबोधजनकत्वं सुप्रत्ययार्थस्य वर्तते इति, सु इत्यस्य वर्तते इति। सत्यम् अस्ति। तर्हि अधुना प्रश्नः कः? प्रश्नः शास्त्रेऽपि उच्यते खलु? एवं शास्त्रे उच्यते, भवताम् आशयः एवं वर्तते, शास्त्रेऽपि प्रकृतिम् अपेक्ष्यैव सु इत्यस्य अर्थविषयकबोधजनकत्वं वर्तते। प्रकृतिम् अनपेक्ष्य सु इत्यस्य अर्थविषयकबोधजनकत्वं नास्ति। एवं खलु? अतः लोकपदस्योपादानाभावेपि न दोषः। एवं खलु? एवम् आचार्य। तर्हि मया उच्यते तथा नास्ति। यतोहि अधुना प्रकृत्यर्थान्वित स्वार्थबोधकत्वं प्रत्ययानां, तर्हि यदा प्रकृतेः कश्चन प्रत्ययः उत्पद्येत तदा प्रकृत्यर्थे प्रत्ययार्थस्य केन संबंधेन अन्वयः इति अन्वयार्थं संबंध ज्ञानार्थं प्रकृत्यर्थः प्रत्ययार्थश्च अपेक्षते। एवंच योग्य संबंधेन इत्युक्ते प्रकृत्यर्थे प्रत्ययार्थस्य येन संबंधेन अन्वय योग्यता वर्तते
तेन संबंधेन अन्वयः भवति। किन्तु इदानीं सप्तम्यधिकरणे इति सूत्रं वर्तते, सप्तमी संज्ञक प्रत्ययानुशासनार्थम्। अस्य सूत्रस्य अर्थः वर्तते अधिकरणे अर्थे सप्तमी भवति इति सामान्यतः। सप्तम्यधिकरणे, सप्तमी अधिकरणे, तर्हि अधिकरणे अर्थे सप्तमी संज्ञकः प्रत्ययः प्रातिपदिकात् भवति। इदानीं प्रकृत्यर्थे अन्वयात् प्रागेव सप्तम्यर्थः अधिकरणम् इति अनुगतम्। सप्तम्यधिकरणे इति सूत्रेणैव अनुशासनात् प्रागेव, इत्युक्ते यदा प्रातिपदिकात् सप्तमी विभक्ति न जाता, सूत्रार्थवेलायामेव क्रमः कः वर्तते? प्रथमतः सप्तम्यधिकरणे इति सूत्रस्य वाक्यार्थबोधः भवति, वाक्यार्थबोधानन्तरम् अधः सूत्रं लक्ष्ये प्रवर्तते, तदा प्रातिपदिकात् सप्तमी संज्ञकः प्रत्ययः उत्पद्यते इति क्रमः। इदानीं लक्ष्ये प्रवृत्तेः प्रागेव यदा सप्तम्यधिकरणे इति सूत्रस्य वाक्यार्थबोधः जातः, तदानीमेव सप्तमी संज्ञक प्रत्ययस्य अर्थः अधिकरणम् इति अवगतं न वा? अवगतम्। इदानीं तु प्रकृतेः अपेक्षा न भवति, प्रकृत्यर्थस्य वा अपेक्षा न वर्तते, यतोहि यावत् सूत्रजन्य वाक्यार्थबोधः न भविष्यति तावत् सूत्रस्य स्योद्देश्यतावच्छेदकस्य ज्ञानं न स्यात्, तावत् प्रवृत्तिः न स्यात्। अतः सप्तम्यधिकरणे इति शास्त्रीयोद्देश्यतावच्छेदक ज्ञानार्थं सप्तम्यधिकरणे इत्येतत् सूत्रजन्य वाक्यार्थबोधः निष्पादनीयः। तदा च तदनन्तरं लक्ष्ये प्रवृत्तिः वक्तव्या। इदानीं लक्ष्ये प्रवृत्ति एतत् अवगतम्, एतत् अवगतं, किन्तु सप्तमी विभक्तिः अधिकरण रूपस्य अर्थस्य वाचिका वर्तते इति सूत्रेण ज्ञायते। सत्यं न तु सप्तमी विभक्त्या। अधुना सप्तमी विभक्तिः वदन्तु, शृणोमि। अर्थविषयकः बोधः सूत्रेण जायते। सूत्रे अधुना सूत्रेण तु संपूर्णः सूत्रार्थः जायते भो। अधिकरणे अर्थे सप्तमी, अधिकरणे अर्थे सप्तमी संज्ञकः प्रत्ययः भवति, एतावान् अर्थः वर्तते। अयम् अर्थः सूत्रेण निष्पन्नः वर्तते। किन्तु सत्यं, तर्हि अत्र सप्तमी इति पदम् अर्थविषयकबोध सप्तमी बोधजनकमस्ति वा? कुत्र? सप्तमी संज्ञकः प्रत्ययः सप्तम्यधिकरणे इत्येतत्। न सप्तम्यधिकरणे इति सूत्रं, सप्तम्यधिकरणे इति सूत्रम् अधिकरणे अर्थे सप्तमी संज्ञकः प्रत्ययः भवति। एतावत् एव, इत्युक्ते विभक्तेः कस्मिन् अर्थे शक्तिः इति शक्तिग्राहकम् इदं सूत्रम्। सप्तमी विभक्तेः कस्मिन् अर्थे शक्तिः इति शक्तिग्रहः जातः। अधुना शक्तिग्रहः जातश्चेत् सप्तमी संज्ञकः प्रत्ययः अधिकरण रूपार्थ बोधजनकः इति बोधः कथं न स्यात्?
स्यादेव स्यादेव। यतो हि अधुना बोधार्थम शाब्द बोधार्थम न ब्रवीमि, अपितु बोधार्थम इत्युक्ते उपस्थित्यर्थम शक्तिग्रहः अपेक्षते। शक्तिग्रहस्तु सप्तम्यधिकरणे इति सूत्रस्य लक्ष्ये प्रवृत्तेः प्रागपि भवति। अधुना वदन्तु, यदा लक्ष्ये एव स्वीकुर्मः यत् सप्तमी संज्ञकः प्रत्ययः अधिकरण रूपम अर्थम बोधयति, इदानीं क्रमः कः अस्ति? मोक्षे इच्छा वर्तते। मोक्षे इत्यत्र मोक्ष प्रातिपदिकात् सप्तमी संज्ञकः प्रत्ययः आगतः। इदानीं मोक्ष ङि इति वर्तते। अत्र सप्तम्यर्थ अधिकरणे अधिकरणस्य प्रकृत्यर्थे मोक्ष पदार्थे अन्वयः वक्तव्यः। अन्वयः कदा भवति? यदा मोक्ष प्रातिपदिकेन मोक्ष रूपार्थस्य उपस्थितिः सप्तमी संज्ञक प्रत्ययेन अधिकरण रूपार्थस्य उपस्थितिः, तदनन्तरम् उभयोः संबन्धः जायते। एवं खलु? एवम् आचार्य, सत्यं। तर्हि यदा सप्तमी संज्ञकेन प्रत्ययेन अधिकरण रूप अर्थस्य उपस्थितिः भवति। किमर्थं? यतो हि सप्तम्यधिकरणे इति सूत्रेण सप्तमी संज्ञक प्रत्ययस्य अधिकरण रूपे अर्थे शक्तिः ग्रहः कारितः वर्तते। आम् आम् आचार्य। तदानीं शक्तिग्रहः अस्ति चेत् प्रकृतिम् अनपेक्ष्यैव सप्तमी संज्ञकेन प्रत्ययेन अधिकरण रूपार्थस्य उपस्थितिः भवति। अवगतम्? तदानीं अधुना सप्तमी संज्ञक प्रत्ययेन या उपस्थितिः अपेक्षते, बोधः तदर्थं शक्तिग्रहस्य अपेक्षा वर्तते, न तु शक्तिग्रहातिरिक्तस्य प्रकृति भागस्य अपेक्षा अस्ति। अतः लोके इति पदस्योपादानाभावे शास्त्रे, शास्त्रे इत्युक्ते प्रक्रियादशायां, प्रक्रियादशा एव शास्त्रम् इत्युच्यते। तर्हि तत्र प्रत्ययस्यापि अर्थविषयक बोधजनकत्वं वर्तते। प्रकृतिम् अनपेक्ष्य अर्थविषयक बोधजनकत्वं वर्तते, तत्रापि अर्थवत्वं स्यात्। एवञ्च इदानीं तस्य प्रातिपदिक संज्ञा वारणार्थं प्रत्यय पर्युदासः आवश्यकः। एवञ्च ग्रन्थकर्तुः प्रत्यय पर्युदासः विफल एव इति कथनम् असंगतं स्यात्। तद्दोषवारणाय लोके इति पदं लक्षणे उपात्तम्। इदानीं लक्षण घटक पदानां सार्थक्यं संजातं, तथा च लक्षणं निष्पन्नम्। एतत् संज्ञा फलभूत विभक्तीतर समभिव्यहारानपेक्षया लोके अर्थ विषयक बोधजनकत्वम् अर्थवत्वम्। तदानीं खट्व इत्यस्य प्रातिपदिक संज्ञा न स्यात् अर्थवत्वाभावात् इति पूर्वपक्षी वदति। कथम्? अधुना खट्व इत्यस्य प्रातिपदिक संज्ञा अपेक्षते, यतः अजाद्यतष्टाप् अजादीनाम् अकारान्तस्य च वाच्यं यद् स्त्रीत्वं तद्योत्ये प्रातिपदिकात् टाप् स्यात्। प्रातिपदिकाधिकारः वर्तते। तर्हि टाप् प्रत्ययोत्पत्त्यर्थं प्रातिपदिकत्वम् अपेक्षते, प्रातिपदिक संज्ञा सिद्ध्यर्थं च अर्थवत्वम् अपेक्षते। अतः खट्व इत्यत्र प्रातिपदिकत्व संपादनार्थम् अर्थवत्वं वक्तव्यं, तच्च न भवति इति कृत्वा अव्याप्तिः। कथं न भवति?
खट्व इत्यस्य प्रातिपदिक संज्ञा। तर्हि एतत् पदेन खट्व इत्यस्य ग्रहणम्। एतत् संज्ञा फलभूत विभक्तिः उत्पत्स्यमान स्वादि विभक्तिः। तदितरः टाप् प्रत्ययः तत्समभिव्यहारापेक्ष्यैव लोके स्त्रीत्व विशिष्ट खट्व विषयक अर्थबोध जनकत्वं खट्व शब्दस्य वर्तते। अनपेक्षया एतत् संज्ञा फलभूत विभक्तितर टाप् प्रत्ययानपेक्षया लोके अर्थ विषयक बोध जनकत्वं नास्ति। तस्मात् खट्व इत्यस्य प्रातिपदिक संज्ञा न स्यात्। राहुल जी, उत्तम जी, गुरुजी। हाँ उत्तम बोलिए जी, गुरुजी। श्रूयते महोदय। अवगम्यते? आम् आम् महोदय। आम्। खट्व इत्यस्मात् शब्दादेव स्त्रीत्व विशिष्ट खट्व अयम् अर्थः प्रतिपादनीयः वर्तते। किंतु खट्व शब्दः टाप् समभिव्यहारेणैव स्त्रीत्व विशिष्ट खट्व रूपम् अर्थं प्रतिपादयति। यतोहि लिंगं प्रातिपदिकस्यैव अर्थः। तथा च खट्व इत्यस्य प्रातिपदिक संज्ञा अपेक्षते तदर्थम अर्थवत्वम् आवश्यकम्। तच्च अर्थवत्वं न सिद्ध्यति यतोहि खट्व इत्यस्य प्रातिपदिक संज्ञा तत्फलभूता विभक्तिः उत्पत्स्यमान सुविभक्तिः तद इतर टाप् प्रत्ययः तत्समभिव्यहारापेक्षयैव लोके स्त्रीत्व विशिष्ट खट्व विषयक अर्थबोध जनकत्वं खट्व शब्दस्य वर्तते। विभक्तितर समभिव्यहारानपेक्षया लोके अर्थ विषयक बोध जनकत्वं नास्ति इति कृत्वा खट्व इत्यस्य प्रातिपदिक संज्ञा न स्यात्। प्रातिपदिक संज्ञायाः अभावे ततः टाप् प्रत्ययः न स्यात्। तर्हि उच्यते यत् अजाद्यतश्टाप् इति सूत्रस्य वैयर्थ्यापत्तिः। अधुना यदि टाप् प्रत्ययः न स्यात् तर्हि अजाद्यतश्टाप् इति सूत्रं व्यर्थं स्यात्। यतोहि क्वचिदपि प्रातिपदिकत्वाभावे टाप् प्रत्ययः भवितुं नार्हति। तर्हि उच्यते यत् अजाद्यतश्टाप् इति सूत्रस्य वैयर्थ्यम् आपादयितुं न शक्यते। यतोहि अव्ययादाप् सुपः अव्ययाद् विहितस्य आप सुपः विहितायाः आपश्च लुग् भवति। एवञ्च अव्ययादाप् सुपः इति सूत्रारंभ सामर्थ्यात् अव्ययेभ्यः टाप् प्रत्ययः स्वीकर्तुं शक्यते। अतः अव्ययेभ्यः टाप् प्रत्ययोत्पत्त्यर्थम् अव्ययादाप् इति सूत्रस्य आवश्यकता वर्तते। अतः सूत्रारंभ सामर्थ्यात् तत्र प्रातिपदिकत्वाभावेपि टाप् प्रत्ययः भविष्यति। तदर्थं खट्व इत्यत्रार्थवत्वं न अपेक्षते इति वक्तुं न शक्यते। तदुपरि सिद्धान्ती वदति यत् सत्यम्। अधुना खट्व इत्यस्य प्रातिपदिक संज्ञा सिद्ध्यर्थं लक्षणस्थं विभक्ति पदं टाप् प्रत्ययस्यापि उपलक्षणं तथा च लक्षण स्वरूपं भवति। एतत् संज्ञा फलभूत विभक्ति टाप् इतर समभिव्यहारानपेक्षया लोके अर्थ विषयक बोध जनकत्वम् अर्थवत्वम्।
तर्हि खट्व शब्दस्य प्रातिपदिक संज्ञा चिकीर्षिता तत्फलभूता विभक्तिः सु उत्पत्स्यमान सुविभक्तिः टाप् प्रत्ययश्च तदितर घटपटादिः तत्समभिव्यहारान् अपेक्षया लोके अर्थ विषयक बोधजनकत्वम् अस्ति अतः अत्र अर्थवत्वम् आगतम् इति कृत्वा तस्य प्रातिपदिक संज्ञा भविष्यति। तदा पुनः पूर्वपक्षी वदति गौरी इत्यत्र ङी प्रत्यय सिद्ध्यर्थम गौर इति इत्यस्य प्रातिपदिक संज्ञा वक्तव्या सा च प्रातिपदिक संज्ञा न सिद्ध्यति गौर शब्दे अर्थवत्वाभावात्। यतोहि अत्र इदानीं विभक्ति पदं टाप् प्रत्ययस्योपलक्षणं वर्तते। अत्र ङी प्रत्यय समभिव्यहारेणैव एतत् संज्ञा फलभूत विभक्ति उत्पत्स्यमान सुविभक्ति टाप् प्रत्ययः तदितर ङी षिद् गौरादिभ्यश्च इति सूत्रेण विहितः ङी तत्समभिव्यहारापेक्ष्यैव लोके अर्थ विषयक बोधजनकत्वं गौर इति प्राति शब्दस्य वर्तते। अनपेक्षया लोके अर्थ विषयक बोधजनकत्वं नास्ति अतः अत्र अर्थवत्वं न स्यात्। तदनन्तरम् अत्र शीघ्रं सिद्धांती वदति यत् ङी प्रत्ययस्यापि उपलक्षणं विभक्ति पदम् अतः गौर इत्यत्र न अर्थवत्वानुपपत्तिः। तदा पूर्वपक्षी इंद्राणि इत्यत्र दोषं ददाति। यतोहि अत्र इंद्र शब्दात् इंद्र वरुण भव इति सूत्रेण ङी प्रत्ययः तत्संयोगशिष्टः आनुगागमश्च भवति तेन इंद्राणि इति रूपस्य सिद्धिः। इदानीम् इंद्र इत्यस्य प्रातिपदिक संज्ञा न स्यात् यतोहि इंद्र इत्यस्य प्रातिपदिक संज्ञा फलभूत विभक्ति उत्पत्स्यमान सुविभक्ति तदितर शब्देन टाप् ङीप् इतर विवक्षितः विभक्ति पदस्य टाप् ङीप् इत्यस्य उपलक्षणत्वात् तर्हि विभक्ति टाप् ङीप् इतर भवति आनुगागमः तत्समभिव्यहारापेक्ष्यैव लोके अर्थ विषयक बोधजनकत्वं वर्तते। अनपेक्षया लोके अर्थ विषयक बोधजनकत्वं नास्ति अतः इंद्र शब्दे अर्थवत्वाभावात् प्रातिपदिकत्वं न स्यात्। तदा सिद्धांती वदति यत् विभक्ति पदं प्रत्ययागमयोः उपलक्षणम् एवंच लक्षणस्वरूपं भवति। एतत् संज्ञा फलभूत विभक्ति प्रत्ययागमेतर समभिव्यहारानपेक्षया लोके अर्थ विषयक बोधजनकत्वम् अर्थवत्वम्। इदानीं खट्व इत्यत्रापि अर्थवत्वानुपपत्तिः न वर्तते गौर इत्यत्रापि अर्थवत्वानुपपत्तिः नास्ति इंद्र इत्यत्रापि अर्थवत्वानुपपत्तिः न वर्तते अतः न दोषः। वस्तुतस्तु अयं दोषः कदा आगतः यदा विभक्ति पदं लक्षणे प्रवेशितं तदा एव दोषः आगतः। एवं चिन्तयन्तु यदि विभक्ति पदं लक्षणे न स्यात् केवलम् एतत् संज्ञा फलभूतेतर समभिव्यहारान् अपेक्षया लोके अर्थ विषयक बोधजनकत्वम् अर्थवत्वम् तर्हि एतत् संज्ञा फलभूतः यः कश्चित् सुप्रत्ययः उत्पत्स्यमान सुप्रत्ययः भवतु उत्पत्स्यमान ङि प्रत्ययः टाप् प्रत्ययः आनुगागमः तदितर
समभिव्यहारान् अपेक्षया लोके अर्थ विषयक बोधजनकत्वम्। तर्हि यतः विभक्ति पदं दत्तं, विभक्ति पदस्य सुपि तिङि च शक्ति वर्तते, विभक्तिश्च सुप्तिङोः विभक्ति संज्ञा स्यात्, तदा एव खट्व शब्दे अर्थवत्वानुपपत्तिः। यतो हि टाप् प्रत्ययः न विभक्तिः, सुप्तिं भिन्नत्वात्। ङी प्रत्ययः न विभक्तिः, सुप्तिं भिन्नत्वात्। आनुगागमः न विभक्तिः, सुप्तिं भिन्नत्वात्। अतः अत्र लक्षणे विभक्ति पदमेव न देयं, तथा च प्रत्ययागमयोः निवेशः न करणीयः भवति। किंच विभक्ति पदस्योपादाना भावे लक्षण शरीरमपि लाघवं भवति। अतः विभक्ति पदं न देयं, केवलम् एतत् संज्ञा फलभूतेतरानपेक्ष एतत् संज्ञा फलभूतेतर समभिव्यहारानपेक्षया लोके अर्थ विषयक बोधजनकत्वम् अर्थवत्वम् एतावदेव लक्षणम् अस्तु। तर्हि भवतां प्रश्नस्य यत् शेखरकृता मूले एवंच शब्दरत्न ग्रंथे विभक्ति पदं किमर्थं दत्तं? शब्दरत्न ग्रंथे तु विभक्तीतर समभिव्यहारान् अपेक्षया लोके अर्थ विषयक बोधजनकत्वम् इति प्रथमतया एव विभक्ति शब्दस्य उपादानं वर्तते। पुनश्च लघु शब्देन्दुशेखरे तत्संज्ञा फलभूत विभक्तितर समभिव्यहारान् अपेक्षया लोके अर्थ विषयक बोधजनकत्वम् अत्र अस्ति शेखर ग्रंथे। तर्हि तत्र विभक्ति पदं किमर्थं दत्तं? तर्हि विभक्ति पदं मंद प्रयोजनार्थं, ये व्युत्पन्नाः न वर्तन्ते इत्युक्ते मंदानां कृते विभक्ति पदस्य प्रयोजनमस्ति। ये व्युत्पन्नाः तेषां कृते विभक्ति पदस्य प्रयोजनं न वर्तते। अतः विभक्ति पदं मंद प्रयोजनकम्। ये अव्युत्पन्नाः सन्ति, सुकुमार मतयः वर्तन्ते, तेषां कृते विभक्ति पदम् आवश्यकम्, विदुषां कृते विभक्ति पदं नावश्यकम्। द्वितीयः भवतां प्रश्नः स्यात्। आचार्य तत्र उक्तं विभक्ति पदम् उपलक्षणं वर्तते प्रत्यय आगमयोः। हाँ, तत्र का युक्ति वर्तते, किमर्थम् एवम् उच्यते? यतो हि विभक्ति पदं यदि उपलक्षणं न स्यात् तदा खट्व इत्यत्र अर्थवत्वं न स्यात्, गौर इत्यत्र अर्थवत्वं न स्यात्। यथा अव्ययदाप्सुपः इति सूत्रे भवता दर्शितमस्ति, आप्सुपः इति उक्तं, तस्मात् साहचर्य समभिव्यहार साहचर्यात् तत्र अव्ययादाप्सुपः इति सूत्रारंभ सामर्थ्यात् अत्र तत्र तु साहचर्यमस्ति इति कारणात् आपः ग्रहणम् अस्तु, परन्तु प्रत्ययस्यापि आनुक् इति आगमः यः उक्तः, आगमस्यापि उपलक्षणेन स्वीकर्तव्यम् इति कथम् आगतम्? यतो हि अधुना इंद्र शब्दस्य प्रातिपदिक संज्ञा वक्तव्या, इंद्राणी। अत्र इंद्र शब्दात् इंद्र वरुण भव इति सूत्रेण ङि प्रत्ययः, ङि प्रत्यय संयोगशिष्टः आनुगागमः, तदा णत्वादिकार्ये कृते इंद्राणी इति रूपं भवति। इदानीम् इंद्र वरुण भव सर्व रुद्र मृड यव यवन मातुलाचार्याणाम् आनुक् इति सूत्रेण इंद्र इत्यस्मात् प्रातिपदिकादेव ङि प्रत्ययः विधीयते खलु। इंद्र इत्यस्य प्रातिपदिक संज्ञा सिद्ध्यर्थम् अर्थवत्वम् अपेक्षते न वा? अपेक्षते एव। तर्हि इंद्र इत्यस्य प्रातिपदिक संज्ञा कथं स्यात् अर्थवत्वाभावात्? यतो हि एतत् संज्ञा फलभूत विभक्ति टाप् ङीप् इतर भवति
आनुगागमः तत्समभिव्यहारापेक्षया एव इंद्र इत्यस्य लोके अर्थविषयक बोधजनकत्वं वर्तते। अतः एतत् संज्ञा फलभूत विभक्ति टाप नीप प्रत्यय इतर आनुगागम समभिव्यहारानपेक्षया लोके अर्थ विषयक बोधजनकत्वस्य इंद्र शब्दे अभावात् अर्थवत्वाभावेन तस्य प्रातिपदिक संज्ञा न स्यात्। तत्रापि प्रातिपदिक संज्ञा इष्यते निप्रत्यय सिद्ध्यर्थम। अतः अत्र विभक्ति पदम प्रत्ययस्य इव आगमस्यापि उपलक्षणम्। यदि च अत्र उच्यते इंद्र वरुण भव सर्व रुद्र मृड यवन यवन मातुलाचार्याणाम आनुक इति सूत्रारंभ सामर्थ्यात् अत्र निप्रत्ययः भविष्यति। तदा अस्मिन् कल्पे सूत्रारंभ सामर्थ्यम् इति वक्तव्यम्। यतो हि अर्थवत्वाभावेपि प्रातिपदिकत्वं स्वीकृतम्, तच्च गौरवं भवति, अतिरिक्ततया कल्पनीयं भवति। सूत्रारंभ सामर्थ्यात् अत्र आनुगागमः निप्रत्ययश्च तदपेक्षया उपलक्षणं स्वीक्रियताम्। तदा च अत्र आनुक् समभिव्यहारापेक्षया लोके अर्थ विषयक बोधजनकत्वेपि इंद्र शब्दे अर्थवत्वं सेत्स्यति। विभक्ति पदस्य आगम इत्यस्यापि उपलक्षणत्वात्। किन्तु एतदपेक्षया विभक्ति पदमेव सूत्रे लक्षणे मास्तु। केवलम् एतत् संज्ञा फल भूतः यः कश्चन प्रत्ययः भवतु, स्वादि विभक्तिर्वा भवतु, आगमः वा भवतु, तदितर समभिव्यहारानपेक्षया लोके अर्थ विषयक बोधजनकत्वम् अर्थवत्वम्। तथा च न क्वचित् दोषः उपलक्षणमपि न स्वीकार्यम्। अर्थवत्वस्य यत् लक्षण शरीरं वर्तते तस्मिन् अपि लाघवं भवति। इत्युक्ते विभक्ति पदस्योपादानाभावे लक्षणं लघुभूतं भवति। अतः विभक्ति पदं व्यर्थमेव। तर्हि किमर्थं शास्त्रकारैः दत्तं शब्दरत्न ग्रंथे लघु शब्देन्दु शेखरे च? तर्हि मंदानां झटिति बोधः यथा स्यात् तदर्थं लक्षणे विभक्ति पदं दत्तं। विदुषां कृते तु विभक्ति पदस्य आवश्यकता न वर्तते। अतः मंद प्रयोजनं विभक्ति पदं, विभक्ति पदस्य मंदानां कृते प्रयोजनं वर्तते, विदुषां कृते प्रयोजनं नास्ति। अवगतम्? अवगतम् आचार्य। हाँ, इदानीम् एतत् संज्ञा इत्यत्र उभयविधः समासः भवितुमर्हति। एषा च असौ संज्ञा च इति एतत् संज्ञा, एतस्य संज्ञा एतत् संज्ञा। कर्मधारय समासः अथ च षष्ठी तत्पुरुष समासः। एषा चासौ संज्ञा च इति एषा संज्ञा इत्युक्ते एतदभिन्ना संज्ञा अयमर्थः। प्रातिपदिक संज्ञा भिन्ना संज्ञा। एतस्य संज्ञा इत्युक्ते वृत्तित्वं षष्ठ्यर्थः। एतद् वृत्ति विशिष्टा संज्ञा। तर्हि यस्य संज्ञापेक्षते तद् वृत्ति या काचिदपि संज्ञा एतत् संज्ञापदेन धर्तुं शक्यते। यथा एकस्यापि
बह्व्यः संज्ञाः भवन्ति। अनु इत्यस्य निपात संज्ञा अपि वर्तते, गति संज्ञा अपि अस्ति, उपसर्ग संज्ञा अपि वर्तते, कर्म प्रवचनीय संज्ञा अपि वर्तते, अव्यय संज्ञा अपि वर्तते, पद संज्ञा अपि वर्तते, अस्ति न वा? तर्हि यदि एतस्य इत्युक्ते अनु इत्यस्य संज्ञा, तर्हि अनु इत्यस्य याः याः संज्ञाः वर्तन्ते तासां सर्वासां संज्ञानाम् एतत् संज्ञापदेन ग्रहणं भवितुमर्हति। यतोहि एतद् वृत्ति विशिष्टा संज्ञा अनु इति शब्दे वर्तमाना संज्ञा, तर्हि सर्वासां संज्ञानां ग्रहणं भवितुमर्हति इति विशेषः। तर्हि अत्र एषा चासौ संज्ञा च एतत् संज्ञा एतस्य संज्ञा एतत् संज्ञा, अत्र कः समासः अंगीकार्यः? तर्हि उच्यते कर्मधारयः। कथं? यतोहि यत्र कर्मधारय समासस्य अन्य समासस्य वा प्रसक्तिः भवति तत्र लाघवात् कर्मधारय समासः एव स्वीक्रियते। भूषणसारे भवद्भिः पठितं स्यात्, पर्यवस्यत् छाब्दबोधः अविदुर प्राक् क्षणस्थिते शक्तिग्रहे अंतरंगत्व बहिरंगत्व कल्पना। कथं? तत्र ईषदेव विचारं वच्मि, यतोहि विषयान्तरं मा भूत्, अत्र बहु विचारः अवशिष्टः वर्तते। यत्र कर्मधारय समासस्य तत्पुरुष समासस्य बहुव्रीहि समासस्य वा प्राप्तिः, तत्र बहुव्रीहि समासापेक्षया तत्पुरुष समासः व्यधिकरण तत्पुरुष समासः अंतरंगः भवति। व्यधिकरण तत्पुरुष समासापेक्षया समानाधिकरण तत्पुरुष समासः कर्मधारयः अंतरंगः भवति। यथा निषादस्थ पतिं याजयेत् इति वाक्यं वर्तते। निषादस्थ पतिं याजयेत्, अत्र निषादानां स्थपतिः निषादस्थपतिः इति षष्ठी तत्पुरुष समासः अपि संभवति। निषादश्चासौ स्थपतिश्च इति निषादस्थपतिः इति कर्मधारयः समासः अपि संभवति। निषादः स्थपतिः यस्य असौ निषादस्थपतिः इति बहुव्रीहि समासः अपि संभवति। तर्हि अत्र सिद्धान्ते मीमांसायां निषादस्थपत्यधिकरणे कर्मधारय समासः समर्थितः। वैयाकरणैः अपि कर्मधारय समास एव स्वीक्रियते। कथं? बहुव्रीहि समासः कुत्र भवति? अन्य पदार्थे। तर्हि यदि बहुव्रीहि समासः वक्तव्यश्चेत् वर्ति घटक पदजन्य पदार्थापेक्षया बहुव्रीहि समासः अन्य पदार्थम अपेक्षते। तत्पुरुष समासस्तु व्यधिकरण तत्पुरुष समासस्तु वर्ति घटक पदजन्य पदार्थातिरिक्तं पदार्थम अन्य पदार्थम न अपेक्षते। राज्ञः पुरुषः, अत्र षष्ठी व्यधिकरण तत्पुरुष समासः राजपदार्थम पुरुष पदार्थम इति वर्ति घटक पदजन्य पदार्थमेव अपेक्षते। चित्रागावो यस्य, अत्र अनेकमन्य पदार्थे इति सूत्रं तु वर्ति घटक पदार्थातिरिक्तम् अन्य पदार्थम अपेक्षते। अतएव अन्य पदार्थे विद्यमानम् अनेकं सुबन्तं सुबन्तेन सह समस्यते इति अर्थः। अतः बहुव्रीहि समासस्य अन्य पदार्थापेक्षत्वात् बहिरंगत्वं, तत्पुरुष समासस्य वर्ति घटक पदार्थ मात्रापेक्षत्वात् अंतरंगत्वं। किंतु तत्पुरुष समासापेक्षयापि कर्मधारय समासः अंतरंगः भवति।
यतो हि तत्पुरुष समासः व्यधिकरण तत्पुरुष समासः भेदम अपेक्षते वर्ति घटक पदार्थम अथ च पदार्थ भेदम यथा राज्ञः पुरुषः। अत्र षष्ठी तत्पुरुष समासः अयं च समासः व्यधिकरण तत्पुरुष समासः एवं च षष्ठी विभक्त्युत्पत्त्यर्थम भेदः अपेक्षते भेदे एव षष्ठी भवति अभेदे तु न षष्ठी तस्मात् पूर्व पदार्थोत्तर पदार्थ भेदमपि षष्ठी इति सूत्रम अपेक्षते किंतु कर्मधारयस्तु भेदम न अपेक्षते अभेदे एव यदा पूर्व पदार्थोत्तर पदार्थयोः परस्परम अभेदः भवति तदा एव कर्मधारय समासः भवति भेदे तु कर्मधारय समासः न भवति। घटश्च पटश्च इति घट पटौ अत्र न कर्मधारयः भेदस्य सत्वात् अतः विशेषणं विशेष्येन बहुलम् इति सूत्रेण यदा कर्मधारय समासः तदा विशेषणं तु अभेद संबंधेनैव विशेषणं विवक्षितं न तु अभेदातिरिक्त संबंधेन। अतः कर्मधारयः भेदानपेक्षत्वात् अंतरंगः तर्हि अत्र एतस्य संज्ञा एतत् संज्ञा इति षष्ठी तत्पुरुष समासस्य प्राप्तिः अथ च एषा चासौ संज्ञा एतत् संज्ञा इति कर्मधारयस्य प्राप्तिः। तर्हि अत्र कः समासः तर्हि पूर्वपक्षी झटति वदितुम् अर्हति यत् अत्र निषादस्थपत्यधिकरणेन अथवा पर्यवस्य छाब्दबोधः अविदुर प्राक्षण स्थितेः शक्तिग्रहे अंतरंगत्व बहिरंगत्व कल्पना इति भट्टोजि दीक्षित प्रणीत कारिका प्रामाण्यात् कर्मधारय एव समासः भवतु किंतु कर्मधारय समास स्वीकारे दोषः कः तर्हि अर्थवत् सूत्र भाष्ये भगवता भाष्यकृता अधातुरिति किम तर्हि अपि काकः सेनायते इत्युक्तम् कर्मधारय समास स्वीकारे अपि काकः सेनायते इति भाष्यासंगतिः तस्य भाष्यस्य किं तात्पर्यम् यत् अपि काकः यदि धातु पर्युदासः न क्रियते तर्हि अपि काकः शेनायते अत्र शेन इत्यस्य प्रातिपदिक संज्ञा स्यात् धातु पर्युदासे तो शेन इव आचरति इति शेनायते तर्हि सनाद्यन्ता धातवः इति सूत्रेण तस्य धातु संज्ञा वर्तते अतः धातु भिन्नः नास्ति इति कृत्वा तस्य प्रातिपदिक संज्ञा न भवति। इदानीं यदि कर्मधारयः समासः स्यात् तर्हि धातु पर्युदासा भावेपि अपि काकः सेनायते इति वाक्ये शेनाय इत्यस्य प्रातिपदिक संज्ञायाः प्राप्तिः न भवति अर्थवत्वाभावात्। कथं तर्हि एषा चासौ संज्ञा एतत् संज्ञा तर्हि एतत् संज्ञा पदेन प्रातिपदिक संज्ञा ग्राह्या तत्फलभूता विभक्तिः सुविभक्ति तदितर ते प्रत्ययः तत्समभिव्यहारापेक्ष्यैव लोके अर्थ विषयक बोधजनकत्वं वर्तते शेनाय इत्यस्य अनपेक्षया नास्ति अतः अर्थवत्वाभावादेव प्रातिपदिकत्वं न स्यात्। तथा च धातु पर्युदासा भावेपि अपि काकः सेनायते इति वाक्य घटक शेनाय इत्यस्य प्रातिपदिकत्वानापत्या धातु पर्युदासस्य यत् प्रयोजनं भगवता भाष्यकृता दत्तं तत् प्रयोजनम् असंगतं स्यात्। अतः अत्र षष्ठी तत्पुरुष समासः स्वीकर्तव्यः। स्वीक्रियते चेत् एतद् वृत्ति विशिष्टा संज्ञा तर्हि सेनाय इत्यस्य या काचित् संज्ञा सा सर्वापि संज्ञा एतत् संज्ञा पदेन ग्रहीतुं शक्यते। तर्हि इदानीं सेनाय इत्यस्य
प्रातिपदिक संज्ञा अपि चिकीर्षिता वर्तते, धातु संज्ञा तु अस्ति एव। अतः एतत् संज्ञापदेन एतद् वृत्ति विशिष्टा धातु संज्ञा गृह्यते। तत्फलभूता विभक्ति ते विभक्ति तदितर घटपटादिः तत्समभिविहारानपेक्षया लोके अर्थ विषयक बोधजनकत्वं वर्तते शेनाय इत्यस्य, अतः अर्थवत्वम् अस्ति। एवञ्च धातु पर्युदासा भावे सेनाय इत्यत्र अर्थवत्वस्य सत्त्वात् तस्य प्रातिपदिकत्वं प्राप्तं, तद्वारणाय धातु पर्युदासः कर्तव्यः इति भाष्यं षष्ठी तत्पुरुष समास पक्षे स्वरसतः संगच्छते, कर्मधारय समास पक्षे तु न संगच्छते। अतः यद्यपि कर्मधारय समास स्वीकारे लाघवं, तथापि भाष्य अधातुः इति किम् अपि काकस्येनायते इति धातु पर्युदासस्य प्रयोजन प्रतिपादक परक भाष्य प्रामाण्येन कर्मधारयः नांगीक्रियते, अपितु षष्ठी तत्पुरुष समासः एव अंगीक्रियते इति सिद्धान्तिना उच्यते। तदा पूर्वपक्षी कथयति यत् षष्ठी तत्पुरुष समास स्वीकारेपि भाष्यासंगतिः तदवस्था। कथं तर्हि कृत्तद्धित समासाश्च इति सूत्र भाष्ये भगवता भाष्यकृता प्रत्यय ग्रहणे यस्मात् सविहितस्तदादेश तदन्तस्य ग्रहणम् अस्याः परिभाषायाः प्रयोजन निरूपणावसरे देवदत्तो गार्ग्य इत्यस्य प्रातिपदिक संज्ञा वारणार्थं कृत्तद्धित समासाश्च इति सूत्रे तद्धित इत्यस्य तद्धितान्त तदादिः अयम् अर्थः वक्तव्यः इत्युक्तम्। यदि तद्धित इत्यस्य तद्धितान्त तदादि अयम् अर्थः न उच्यते, केवलं तद्धितान्तं प्रातिपदिक संज्ञकं भवति, तर्हि देवदत्तो गार्ग्य विसर्गरहितः, गार्ग्य पदोत्तर विसर्गः न वर्तते, विसर्गरहितः देवदत्तो गार्ग्य अयं समुदायः अपि तद्धितान्तः भवति। अतः तस्यापि प्रातिपदिक संज्ञा स्यात्। तद्वारणार्थं कृत्तद्धित समासाश्च इति सूत्रे प्रत्यय ग्रहण परिभाषया तदाद्यंसः आनेयः। एवञ्च तदादि विशेष्यक तद्धित विशेषणक तदन्त विधौ प्रत्ययान्त तदादि तद्धितान्त तदादि अयम् अर्थः संपादनीयः। अयं विचारः पूर्वमपि आगतः, अतः किञ्चित् शीघ्रतया वच्मि। तर्हि देवदत्तो गार्ग्य अयं समुदायः तद्धितान्त तदादि न भवति इति कृत्वा तस्य प्रातिपदिक संज्ञा न स्यात्। एतेन किम् आगतं? यदा तदाद्यंसस्य उपस्थितिः न भवति तदा देवदत्तो गार्ग्य इत्यत्र प्रातिपदिकत्वं प्रसक्तं, तदाद्यंसस्य उपस्थितिः भवति तदा तद्धित इत्यस्य अर्थः तद्धितान्त तदादिः। एवञ्च देवदत्तो गार्ग्य इत्यस्य तद्धितान्त तदादित्वाभावात् प्रातिपदिक संज्ञा न भवति। अत्रैव भाष्यकर्तुः तात्पर्यम्। इदानीं पूर्वपक्षी वदति यत् प्रत्यय ग्रहण परिभाषया तदाद्यंसस्य उपस्थितेः यत् प्रयोजनं भगवता भाष्यकृता दत्तं तद् असंगतं स्यात्। कथम्? इदानीं प्रत्यय ग्रहण परिभाषया तदाद्यंसस्य उपस्थितिः कृत्तद्धित इति सूत्रे मास्तु, केवलं तद्धितान्तं प्रातिपदिक संज्ञकं भवति। अर्थवद् इत्यनुवर्तते खलु? एवञ्च अर्थवत् तद्धितान्तं प्रातिपदिकम्। अत्र देवदत्तो गार्ग्य इत्यत्र प्रातिपदिकत्व अर्थवत्वम् एव नास्ति। कथं? यतोहि यस्य प्रातिपदिक संज्ञा चिकीर्षिता तत् एतत् पदेन ग्राह्या। तर्हि एतस्य देवदत्तो गार्ग्य इत्यस्य प्रातिपदिक संज्ञा तत्फलभूता विभक्तिः उत्पत्स्यमान सुविभक्तिः तदितर गार्ग्य शब्दात् समागता सुविभक्तिः तत्समभिव्यहारापेक्ष्यैव देवदत्तो गार्ग्य इत्यस्य लोके अर्थ विषयक बोधजनकत्वम् अस्ति। तत्समभिव्यहारानपेक्षया
लोके अर्थ विषयक बोधजनकत्वं न वर्तते। अतः अर्थवत्वाभावादेव देवदत्तो गार्ग्य इत्यस्य तद्धितान्तत्वेपि अर्थवत्वाभावात् प्रातिपदिक संज्ञायाः प्राप्तिः न वर्तते। तर्हि तस्य प्रातिपदिक संज्ञा वारणार्थं प्रत्यय ग्रहण परिभाषया तदाद्यंसस्य उपस्थितिः भगवता भाष्यकृता कारिता तद् भाष्यम् अधुना असंगतं स्यात् इति षष्ठी तत्पुरुष समासेपि दोषः। यद्यपि अत्र कर्मधारय समास स्वीकारेपि दोषः वारयितुं न शक्यते। सिद्धांती प्रष्टुं शक्नोति यत् किं भवद्भिः षष्ठी तत्पुरुष समास स्वीकारे अयं दोषः, कर्मधारय समास स्वीकारे अयं दोषः न भवति। उभयथापि दोषः वर्तते। षष्ठी भवतु कर्मधारयः वा भवतु, उभयथापि अत्र दोषः वर्तते। परं कर्मधारय समास स्वीकारे तु उभयत्र दोषः अपि काकस्य नायते इति भाष्यमपि असंगतम्। एवञ्च देवदत्तो गार्गे इत्यस्य प्रातिपदिक संज्ञा बारक परक भाष्यमपि असंगतम्। यदि कर्मधारय समास स्वीकारे उभयत्र भाष्यासंगतिः, षष्ठी तत्पुरुष समासे तु एकत्र वारयितुं शक्यते अपि काकस्य नायते इत्यत्र। केवलं देवदत्तो गार्ग्य इत्यस्य प्रातिपदिक संज्ञा वारण परकं भाष्यम् अत्र कल्पे असंगतम्। तर्हि सिद्धांती वदति सत्यम्, अत्र भगवता भाष्यकृता तदा प्रत्यय ग्रहण परिभाषायाः प्रवृत्त्यभावे कृत्तद्धित समासाश्चैति सूत्रस्य कीदृशः अर्थः कल्पितः। तर्हि अर्थवदन्तं यत् तद्धितान्तं तत् प्रातिपदिक संज्ञकं स्यात्। तद्धित इत्यस्य प्रत्यय ग्रहणे तदन्तग्राह्य इत्यनेन तद्धितान्तं, तत्र अर्थवत्वं विशेषणं भवति, अतः तत्रापि तदन्त विधि। एवञ्च अर्थवदन्तं यत् तद्धितान्तं तत् प्रातिपदिक संज्ञकं स्यात्। अधुना अर्थवदन्तम् इत्युक्ते अर्थवान्, अन्ते यस्य समुदायस्य ससमुदायः अर्थवदन्तः। तर्हि देवदत्तो गार्ग्य घटक गार्ग्य शब्दे अर्थवत्वं वर्तते। यतोहि एतस्य गार्ग्य इत्यस्य प्रातिपदिक संज्ञा फलभूत विभक्तिः उत्पत्स्यमान सुविभक्तिः तदितर घटपटादिः तत्समभिव्यहारानपेक्षया लोके अर्थ विषयक बोधजनकत्वं गार्ग्य इत्यस्य वर्तते। अतः अर्थवान अस्ति गार्ग्य शब्दः, अर्थवदन्तः समुदायः देवदत्तो गार्ग्य इति स तद्धितान्तोऽपि अस्ति। एवञ्च अर्थवदन्तं यत् तद्धितान्तं तत् प्रातिपदिक संज्ञं स्यात्। एवञ्च अर्थवान् गार्ग्य शब्दः तदन्तः तद्धितान्तश्च देवदत्तो गार्ग्य इति तस्य प्रातिपदिक संज्ञायाः प्राप्ति वर्तते। तद्वारणार्थमेव भगवता भाष्यकृता प्रत्यय ग्रहणे यस्मात् स विहितस् तदादेश तदन्तस्य ग्रहणम् इत्यनया परिभाषया तदाद्यंसस्य उपस्थितिः कारिता। एवञ्च एतत् संज्ञा इत्यत्र षष्ठी तत्पुरुष एव समासः धातु पर्युदासस्य प्रयोजन प्रतिपादक भाष्य प्रामाण्यात्। अतः इदानीं लक्षणं संपन्नम्। एतत् संज्ञा फलभूतेतर समभिव्यहारानपेक्षया लोके अर्थ विषयक बोधजनकत्वम् अर्थवत्वम्। एतत् विभक्ति पदं नावश्यकम् इति पूर्वमेव प्रतिपादितम् आसीत्। एतत् संज्ञा फलभूत इतर समभिव्यहार अनपेक्षया लोके अर्थ विषयक बोधजनकत्वम् अर्थवत्वम्। एतादृश लक्षण स्वीकारेपि एधां चक्रे अत्र एधाम् इत्यस्य अर्थवत्वाभावात् प्रातिपदिकत्वं न स्यात्। कथम्? एध इत्यस्मात् धातोः लिट् लकारे एध लिट् इति जाते
एध लिट् इति जाते अत्र इजादेश्च गुरुमतो नृच्छः इति सूत्रेण आम प्रत्यये एध आम लिट् इति जाते आमः इति सूत्रेण लिटः लुकि तदनन्तरं क्रिञ्चानुप्रयुज्यते लिटि इति सूत्रेण क्रिपरक लिट् इत्यस्य अनुप्रयोगे प्रक्रिया कृते इत्युक्ते क्रि इत्यस्य द्वित्वं सर्वां प्रक्रियां न वदामि अन्यथा विलम्बः स्यात्। तर्हि एधां चक्रे इति स्थिते अधुना एधाम इत्यस्य प्रातिपदिक संज्ञायां ततः सुविभक्तौ अव्ययादाप सुपः इति सूत्रेण सुपः लुकि कृते एधाम इत्यस्य सुप्तिङन्तं पदम इति सूत्रेण पद संज्ञायां मोनुस्वारः इति सूत्रेण अनुस्वारे कृते अनुस्वारस्य यै परसवर्णः इति सूत्रेण परसवर्णे कृते एधां चक्रे इति रूपं भवति। एवञ्च एधाम इत्यस्य पद संज्ञायां अनुस्वारस्य यै परसवर्णः अथवा वा पदान्तस्य इति सूत्रेण परसवर्णः अथ च तिङ तिङः अतिङन्तात् परं तिङन्तं निहन्यते इत्यर्थकेन एधाम इति सुबन्तम् अस्ति अतः तस्मात् परं चक्रे इति तिङन्तं निहन्यते अथ च निघातस्वरस्यापि सिद्धिः भवति। इदानीम् एधाम इत्यस्य अर्थवत्वाभावात् प्रातिपदिक संज्ञानस्य किंचित ये नूतनाः छात्राः वर्तन्ते तेषां ज्ञानार्थं वदामि। एधाम इत्यस्य कृत्तद्धित समासाश्च इति सूत्रेण कृदन्त तदादित्वात् प्रातिपदिक संज्ञा। यतोहि कृत संज्ञा विधायकं सूत्रं वर्तते। नूतनाः जानन्ति एधाम इत्यस्य प्रातिपदिक संज्ञा कथं भवति। यदि जानन्ति चेत् तद् अतिरिच्य अग्रे वक्ष्यामि, यदि न जानन्ति चेत् बोधयिष्यामि। उत्तम जी आं महोदय। जानन्ति ये नूतनाः छात्राः वर्तन्ते न जानन्ति अन्य महोदय कथयन्तु। हाँ तर्हि वदामि। तर्हि एधाम इत्यत्र कः कृत् प्रत्ययः। यदा कृत् प्रत्ययः स्यात् तदा एव कृदन्त तदादि एधाम इति वक्तुं शक्यते। तर्हि अधुना कृत् संज्ञा विधायकं सूत्रं वर्तते कृदतिङ्। सन्निहित धात्वधिकारे तिङ् भिन्नः प्रत्ययः कृत् संज्ञकः स्यात् इति सूत्रस्य अर्थः। सन्निहित धात्वधिकारे इत्युक्ते धातोः त्रयः अधिकाराः वर्तन्ते। केवलम् एकं सूत्रमस्ति धातोः इत्यपि अधिकारसूत्रम्। धातोः कर्मणः समानकर्तृकाद् इच्छायां वा अत्रापि धातोः इत्यस्य अधिकारः। एवञ्च धातोरेकाचो हलादे क्रिया समभिव्यहारे यङ् अत्रापि धातो इत्यस्य अधिकारः। तर्हि सन्निहित धात्वधिकारः इत्युक्ते कृदतिङ् इति सूत्रं यत्र वर्तते तत् सन्निहितं वर्तते धातोः इति सूत्रं। तस्य अधिकारे तिङ् भिन्नः प्रत्ययः कृत् संज्ञको भवति। तर्हि धातोः इति सूत्रं संपूर्णे तृतीयाध्याये अधिक्रियते। धातोः इति सूत्रं तृतीयाध्यायस्य समाप्तिपर्यन्तम् अधिक्रियते। तर्हि इजादेश्च गुरुमतो नृच्छः इति सूत्रेण इदं सूत्रं तृतीयाध्यायस्य द्वितीये पादे वर्तते।
एवञ्च परोक्षे लिट् इदमपि सूत्रं तृतीयाध्याये एव वर्तते। तथा च लिट् इत्यस्यापि कृत्संज्ञा, आम् इत्यस्यापि कृत्संज्ञा, लिट् इत्यस्यापि कृत्संज्ञा, आम् इत्यस्यापि कृत्संज्ञा भवितुमर्हति। एवञ्च आम् इत्यस्यैव कृत्संज्ञा स्वीक्रियते। किमर्थम् इति अग्रे वक्ष्यामि। तथा च अत्र कृत् प्रत्ययः आम् इति, कृदन्त तदादि भवति एधाम् इति, एवञ्च कृत् यो मान्तः एजन्तश्च तदव्ययं स्यात् इत्यर्थकेन कृन्मेजन्तः इति सूत्रेण एधाम् इत्यस्य अव्ययसंज्ञा। अधुना एधाम् इत्यस्मात् सुविभक्ति उत्पत्त्यर्थं तस्य प्रातिपदिक संज्ञा अपेक्षते। प्रातिपदिक संज्ञा संपादनार्थं च अर्थवत्वम् अपेक्षते। अधुना यतोहि कृत् तद्धित समासाश्च इति सूत्रेपि अर्थवत्वम्, अर्थवत् पदस्य निवृत्तिः वर्तते। एवञ्च कृदन्त तदादि अर्थवत् प्रातिपदिकं भवति। कृदन्त तदादि तु अस्ति एधाम्। अधुना भवान् प्रष्टुमर्हति लिट् यद्यपि कृत् प्रत्ययः तथापि किमर्थं नात्र स्वीक्रियते। तर्हि उच्यते कृत् यो मान्तः, लिट् कृत् वर्तते किन्तु मान्त नास्ति। आम् कृत् अपि वर्तते, मान्त अपि अस्ति। यदि कृत् इत्यनेन लिट् प्रत्ययः स्वीक्रियते चेत् एधाम् इत्यस्य अव्ययसंज्ञा न स्यात्। अथ च यदि कृत् प्रत्ययः लिट् तदा एधाम् इति कृदन्त तदादि न भवति। यतोहि कृत् प्रत्ययस्य या प्रकृतिः, कृत् प्रत्ययः यस्माद् विहितः, तर्हि कृत् प्रत्ययः कस्माद् विहितः वर्तते, एध इत्यस्माद् विहितः। यद्यपि स आदिः वर्तते एवञ्च लिट् अन्ते अस्ति किन्तु मध्ये आम् प्रविष्टः वर्तते, मध्ये आम् प्रविष्टः वर्तते। अयम् आम् प्रत्ययस्तु एध इत्यस्मादेव विहितः, किन्तु लिट् प्रत्यय परोक्षे लिट् इति सूत्रेण लिट् प्रत्ययस्तु एधाम् इत्यस्मात् न विहितः वर्तते, केवलम् एध धातोः लिट् प्रत्ययः। एवञ्च तदनन्तरम् इजादेश्च गुरुमतो नृच्छः इति सूत्रेण लिटि परतः आम्। तथा च यदि कृत् प्रत्ययेन लिटः ग्रहणं स्यात् तर्हि तस्य कृदन्त तदादित्वेपि कृत् यो मान्तः, कृत् संज्ञकः यः मान्तः तस्य अव्यय संज्ञा स्यात्। तर्हि लिट् कृत् संज्ञकः यद्यपि तथापि स मान्तः न वर्तते, अतः अव्यय संज्ञा न स्यात्। एवञ्च यधाम् इत्यस्मात् उत्पन्नस्य सुप्रत्ययस्य लुक् अपि न स्यात्। अतः अत्र कृत् प्रत्ययः आम्, कृदन्त तदादिः एधाम्, तत्र अर्थवत्वम् अपेक्षते, इदानीं न भवति। यतोहि एतस्य एधाम् इत्यस्य प्रातिपदिक संज्ञा तत् फलभूता विभक्त, तत् फलभूतः सु विभक्ति नास्ति, इदानीं सु तदितर चक्रे इति तत्समभिव्यहारापेक्ष्यैव एधाम् इत्यस्य लोके अर्थविषयकबोधजनकत्वं वर्तते, अनपेक्षया लोके अर्थविषयकबोधजनकत्वं नास्ति। अतः एधाम् इत्यस्य अर्थवत्वाभावात् प्रातिपदिक संज्ञा न स्यात् इति पूर्वपक्षी आशंकते। तस्य समाधानम् अथ च इतोपि अत्र विचाराः वर्तन्ते, तत्सर्वं श्वः निवेदयिष्यामि। इदानीं छात्राणां जिज्ञासा अस्ति चेत् कृपया वदन्तु। मम अद्य ज्वरः अपि आसीत्। अत्र बहु शैत्यं भवति खलु? अत्रापि महोदय, अत्रापि बङ्गप्रदेशे बहूनां तथैव भवति। मम तु बहवः अन्यत्र गताः सन् अध्यापकाः, ते सर्वे ज्वरपीडिताः सन्तः विश्वविद्यालये आगताः।
अतः कदाचित् भीतिः जायते हाँ, यत् तस्मात् कारणात् तु न संक्रमणं जातम्। अतः अद्य रात्रौ श्वः भोजनं न कर्तव्यम्। भोजनं न क्रियते तदा तु न दोषः। कथं हाँ? कथं भोजनेन वारणम् इति तु नास्ति, भोजनं भोजनेन क्रियते वारणं अतः भवति। यदि ज्वरः आगच्छति अतः अथवा ज्वरागमनस्य संभावना भवति तदा भोजनं त्यज्यताम्। भोजनम् आश्रित्यैव रोगाः तिष्ठन्ति खलु। हाँ, केवलम् उष्णं जलं पीयतां तावता वारणं भवति ज्वरस्य। परन्तु चिकित्सकाः तु कथयन्ति उत्तमं भोजनं कर्तव्यं, यतोहि औषधादिकं न न तदनुसृत्य भो क्रियते। इदानीं भवन्तः स्वकीयान् पितृचरणान् पृच्छन्तु। तेषां काले यदा ज्वरः आगच्छति स्म तदानीं यस्मिन् दिने ज्वरः आगच्छति स्म तस्मिन् दिने भोजनं तु रोगिभ्यः न दीयते स्म। तदग्रिमदिने किञ्चित् बार्लिक्स् भवति स्म अथवा अन्नादिकं किञ्चित् किञ्चित् दीयते स्म। तदनन्तरं यदा पुनः दिवा शयनं न कर्तव्यम्, अयमपि निषेधः आसीत्। किन्तु इदानीं तु आधुनिकाः वर्तन्ते, ते पृथक् पृथक् वदन्ति। विपरीतं सञ्जातम्। हाँ हाँ। अतः अस्मिन् काले तु यदा कदाचित् एवं स्यात् यत् ज्वरः आगच्छति अथवा काशः आगच्छति, शैत्याधिक्यं भवति, तदानीं तु भोजनं न कर्तव्यम्। अस्तु। जिज्ञासा अस्ति चेत् कृपया पृच्छन्तु। राहुल जी? हाँ नास्ति इति मन्ये आचार्य। हाँ, अस्तु चेत् समापयामि। आदिशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। विद्यागुरूणां पादपद्मयोः वाक्यपुष्पाञ्जलिं समर्प्य सर्वान् विदुषश्च प्रणम्य अत्रैव विरमामि। पुनः श्वः मिलिष्यामः। स्थापकाय च धर्मस्य सर्वधर्मस्वरूपिणे अवतारवरिष्ठाय रामकृष्णाय ते नमः। रामकृष्णाय ते